श्रीमद्गीताभाष्ये त्रयोदशः अध्यायः तत्र 17 श्लोकः। ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम्। पुनरपि तस्यैव क्षेत्रज्ञस्य स्वरूपमेव उपपादयति। क्षेत्रज्ञः जीवः प्रत्यगात्मा तमेव पुनरपि स्पष्टप्रतिपत्त्यर्थं तदीयं स्वरूपम् उपपाद्य परिचाययति। हे अर्जुन, इदम् आत्मतत्त्वं प्रत्यगात्मतत्त्वं ज्योतिषामपि ज्योतिः, तत् ज्योतिषामपि ज्योतिः, अत एव हेतोः तमसः परम् इति अभियुक्तैः ज्ञानिभिः आत्मतत्त्वविज्ञानिभिः उच्यते। एवं इदं ज्ञानं ज्ञेयम् एवं ज्ञानगम्यञ्च। इदं ज्ञानम् इदं जीवतत्त्वं यद्वर्तते, अध्यात्मतत्त्वम् आत्मतत्त्वं प्रत्यगात्मतत्त्वं, तत् ज्ञानं ज्ञानस्वरूपं ज्ञेयं ज्ञातुं योग्यमपि। एवं ज्ञानेन तत् आत्मतत्त्वं ज्ञेयम्। तत् कुत्र अस्ति? सर्वस्य हृदि प्रतिष्ठितम्। सर्वस्यापि भूतसामान्यस्यैव हृदि, हृदयस्थाने, मुख्यस्थाने, प्रधानस्थाने तत् विष्ठितं, विशेषेण स्थितं, भगवदन्तर्यामिकं भूत्वा स्थितम् इत्यर्थः। तदेव विशेषेण स्थितिः। भगवदधीनं भूत्वा इदम् आत्मतत्त्वं प्रत्यगात्मतत्त्वं जीवतत्त्वं प्रत्येकस्मिन्नपि स्थितं। तत्र चेतनाचेतनादिभेदः अपि नास्ति। अचेतनेष्वपि, तरुगुल्मादिष्वपि, वृक्षादिष्वपि, प्राणिष्वपि, जीवजन्तुषु, कृमिकीटादिषु, स्थावरादिषु, अणुरेणुतृणकाष्ठादिष्वपि सर्वत्रापि एतत् विशेषेण परमपुरुषेण सह स्थितं। यतोहि स एव वक्ति अनेन जीवेन आत्मना अनुप्रविश्य नामरूपे व्याकरवाणी। अतः एतत् हृदि विशेषेण स्थितम् इति आत्मतत्त्वस्य एतस्य क्षेत्रज्ञस्य स्वरूपं वक्ति। क्षेत्रे एव वर्तते, क्षेत्रविकारो यो वर्तते तत्कृतेपि इदम् अधीनं भवति। तेन सहैव भूत्वा तद्गतदोषेभ्यः असंस्पृष्टः सन् एषः अग्रेसरः भवेत्, अग्रे गच्छेत्, परमपुरुषस्थानं प्राप्नुयात्। भगवदुपासनम् एतस्मिन्नेव स्थित्वा सः कुर्यात्, मार्गान्तरं नास्ति।
एतस्मिन्नेव विद्यमानः एतस्मिन् पाञ्चभौतिके देहे विद्यमानः एव एषः भगवदधीनो भूत्वा भगवत्सङ्कल्पेन भगवदुपासनादिकं कृत्वा एतस्मात् क्षेत्रात् विमुक्तो भवति। अतः क्षेत्रज्ञत्वेन रूपेण अस्य आत्मतत्त्वस्य स्वरूपज्ञानं सर्वप्रथमम् अपेक्षितम्। क्षेत्रे विद्यमानत्वेन रूपेण क्षेत्रात् भिन्नत्वेन रूपेण अस्य स्पष्टप्रतिपत्तिः भवति चेदेव स्वां स्वयं सम्यग् अवजानाति चेदेव स्वयम् एतस्मात् प्रकृतिमण्डलात् कामक्रोधलोभमोहादि गुम्फितात् एतस्मात् क्षेत्रात् विनिर्मुक्तो भवितुमर्हति। अतः क्षेत्रं क्षेत्रे विद्यमानत्वेन रूपेण क्षेत्रविषयकपरिपूर्णज्ञानसम्पद्भरितत्वेन रूपेण एषः क्षेत्रज्ञः जीवः ज्ञेयः अवगन्तव्यः। अतः क्षेत्रज्ञ योगविभागः अयम्। क्षेत्रज्ञस्य क्षेत्रेण सह योगः वर्तते, सम्बन्धो वर्तते चेदेव एषः एतस्मिन् क्षेत्रे विद्यमानः सन् अध्यात्मौपैकान् गुणान् सम्पाद्य तद्वारा आत्मतत्त्वं जीवतत्त्वं क्षेत्रज्ञतत्त्वम् इदमित्थन्त्वेन रूपेण अवगत्य स्वां स्वयम् अवगत्य स्वस्मिन् भगवदन्तर्यामित्वम् अनुसन्धाय उपासनादिकं विधाय परमपुरुषस्य निरन्तरं ध्यानं परमपुरुषस्य तस्य ध्यानार्चनप्रणामादिकं शरणागतो भूत्वा कृत्वा कुर्वन्नेव एषः अग्रे सर्तुं शक्नोति। तद्विना अन्यः मार्गः नास्ति। अतः एतत् स्पष्टयति क्षेत्रज्ञस्य स्वरूपमिदं यद्यपि भिन्ना प्रकृतिरष्टधा इत्येवं रूपेण पूर्वमेव अनेनैव भणितं तदुक्तं यद्वर्तते तदेव अत्र प्रकृतिसंसृष्टत्वेन रूपेण अस्य जीवस्य स्वरूपं कथं भवति इति ज्ञापनं कर्तुम् इदमुपपादयति। अत्र क्षेत्रज्ञस्य स्वरूपं तत् ज्योतिषामपि ज्योतिः ज्योतिंषि इत्येवं रूपेण प्रसिद्धानि यानि वर्तन्ते दीपादीनि अग्न्यादीनि सूर्यचन्द्रादीनि तेषां ज्योतिषामपि तत् एव ज्योतिः प्रकाशकम्। सत्यं खलु? अयं दीपः इत्येवं रूपेण परिज्ञानमपि आत्मतत्त्वे कश्चन प्रकाशः अस्ति चेदेव अवगन्तुं शक्नोति। आत्मतत्त्वमेव नास्ति तर्हि प्रकाशतत्त्वस्य अवगतिर्वा कथं भवति? अयं चन्द्रमाः, अयं सूर्यः, अयं दीपः, अयं वह्निः, अयं मणिः, सूर्यकान्तमणिः, रत्नमणिः इत्यादिरूपेण वा कथं सः विजानीयात्?
अतः एतेन ज्ञानस्वरूपरूपेण जीवेन एव जीवे सति एव अवगन्तुं प्रभवति। अतः अयं ज्योतिः, इयं ज्योतिः, ज्योतिस्वरूपः अयं दीपः इत्याकारकं परिज्ञानमपि सति एव जीवे सम्भवति। अतः ज्योतिषामपि अयं ज्योतिः, तेषां ज्योतिस्वरूपाणां दीपादीनामपि अयं क्षेत्रज्ञः प्रकाशकः। तदेव ज्योतिः प्रकाशकं दीपादित्यानामपि आत्मप्रभारूपं ज्ञानमेव प्रकाशकम्। आत्मा जीवः प्रत्यगात्मा, सः ज्ञानघनः ज्ञानस्वरूपः, ज्ञानमेव तदीयं स्वरूपम्। अधस्तात् उपरिष्टात् अन्तः बहिः पार्श्वतः सर्वतः अपि ज्ञानमेव तत्। ज्ञानस्वरूपस्य तस्य ज्ञानं यदि विसृष्टं भवति, बहिर्निर्गच्छति, विषयं संस्पृशति, तदानीमेव अवगच्छति। तदानीं यदि दीपः अस्ति तेन विषयस्य अवगमनं न भवति। दीपो अस्ति, अतः अत्र विद्यमानम् उपनेत्रम् अवगच्छ इति चेत् नावगन्तुं शक्यते। तदानीं मच्चक्षुषः विस्तारः अपेक्षितः, चक्षुरुन्मीलनमपेक्षितं, न निमीलनं तावतापि न भवति। चक्षुरुन्मीलनमस्ति, प्रकाशो अस्ति, तथापि एषः आत्मा स्वतः तत् द्रष्टुम् इच्छन् स्व इन्द्रियं यावता न प्रेरयति तावता विषयसंस्पर्शेण आत्मनि ज्ञानमेव न जायते। अतः यद्यपि दीपः प्रकाशकः, तादृशदीपस्यापि अपेक्षया दीपादीनामपि प्रकाशकत्वेन रूपेण विद्यमानः अयं प्रत्यगात्मा जीवः। अतः आत्मप्रभारूपं ज्ञानमेव प्रकाशकम्। आत्मा जीवः, तस्य या प्रभा ज्ञानं तदेव प्रकाशकम्। आत्मनि ज्ञानमेव नास्ति तर्हि तस्य प्रकाश एव न भवति। अत एव वदन्ति खलु अध्यापनवेलायामपि, हम तो पढ़ा सकते हैं, कुछ उसमें तो कुछ हो नहीं चाहिए ना इति वदन्ति। यदि किंचित् तत्र अस्ति तर्हि उक्तम् अवबुद्धं भवति, प्रकाशितं द्रष्टुं शक्नोति, अवगन्तुं शक्नोति। यदि तस्मिन्नेव किमपि नास्ति तर्हि न भवितुमर्हति। तदस्ति, आच्छन्नं वर्तते, तदाच्छादनं यदि वयं निस्सारयामः तदानीं तु सा प्रभा निष्प्रतिबन्धा प्रवहति इत्यर्थः, प्रवहते। यदा च ज्ञानस्य तस्य प्रभारूपेण प्रवाहः भवति तदानीं तु अवगन्तुं शक्नोति। अतः ज्ञानप्रवाहः यो वर्तते स एव प्रकाशकः। अतः एषः आत्मा ज्योतिषामपि ज्योतिः। दीपादयः तु विषयेन्द्रियसन्निकर्षविरोधिसं तमस निरसनमात्रं कुर्वते। दीपादिकं किं करोति इति चेत् विषयसन्निकर्षः भवेत्। विषयसन्निकर्षः तमसा प्रतिबन्धितो भवति। विषयेन्द्रियसन्निकर्षः तमसा प्रतिबन्धितो भवति,
तादृश तमोरूप प्रतिबंध निरसन मात्रमेव दीपः करोति। तमोरूप प्रतिबंधन निरसन मात्रेण पुरतः विद्यमानस्य वस्तुनः ज्ञानं न जायते। यावता अयमात्मा स्वीयम् इंद्रियं न प्रेरयति, नाम अयमात्मा स्वीयं ज्ञानं यावता न प्रवाहयति तावत्पर्यन्तं तु अवगन्तुमेव न प्रभवति। अतः एतेषां दीपादीनाम् अपेक्षयापि प्रकृष्टप्रकाशविशिष्टः अयमात्मा प्रत्यगात्मा इत्यवबोधयति। तावन्मात्र तदेव वदन्ति दीपादीनां कृते इन्द्रियसन्निकर्षादीनां कृते यः विरोधीभूतः तमो विशेषः तन्निरसनमात्रं कुर्वते तावन्मात्रेणैव तेषां प्रकाशकत्वं। केवलम् इन्द्रिय सन्निकर्ष विरोधि तमो निरसन मात्रेणैव तेषां प्रकाशकत्वं। तावता प्रकाशितं न भवति, आत्मनः ज्ञानं तत्र प्रवाहितं भवेत्। आत्मगतं प्रभारूपेण विद्यमानं ज्ञानं तदेव धर्मभूतज्ञानम् इत्येवं रूपेण सिद्धान्ते उच्यते। तत्प्रवाहः भवेत्। यावता ज्ञानस्वरूपस्य तस्य प्रत्यगात्मनः धर्मभूतज्ञानस्य प्रवाहः न भवति, तत् विषयं न स्पृशति, तावता न भवति। तादृश विषय संस्पर्शनार्थं कदाचित् एव इन्द्रियादीनां प्रत्यक्षे बाह्यप्रत्यक्षे एव अपेक्षा भवति। आन्तरप्रत्यक्षे तु केवलं ज्ञानमेव गच्छति। तत्र इन्द्रियसन्निकर्षादीनां बाह्य प्रभाविशेषरूपेण विद्यमानानां प्रकाशानामपि अपेक्षा नास्ति। यदा ध्यानमग्नो भूत्वा विषयचिन्तनं कृत्वा तद्विषयकं साक्षात्कारं प्राप्नोति, तत्र तु ज्ञानमेव प्रवहते, न तत्र चन्द्रसूर्यादीनां वा दीपादीनां वा प्रकाशरूपेण प्रवाहः। अतः तत्र तमोनिरसनमपि तज्ज्ञानमेव करोति। प्रतिबन्धकरूपेण विद्यमानतमोनिरसनमपि ज्ञानमेव करोति। अतः तज्ज्ञानम् आत्मगतं ज्ञानं यद्वर्तते, आत्मनः ज्ञानम् अथवा आत्मा ज्ञानस्वरूपरूपेण विद्यमानस्य तस्य ज्ञानं यद्वर्तते तत् ज्योतिषामपि ज्योतिः। अत एव हेतोः तमसः अपेक्षयापि एतत् उत्कृष्टम्। कदाचित् तमः अस्ति चेदपि ज्ञानं तु प्रवहते। अन्धकारभूयिष्ठे प्रकोष्ठे योगी उपविश्य परमपुरुषस्य सततम् अनुध्यानं करोति, तत्र तु ज्ञानं प्रवहते। अन्धकारः तत्र अस्ति, तमः अस्ति चेदपि तत् प्रवहते। तमः तत्कृते प्रतिबन्धकः एव न। अतः सत्यपि प्रतिबन्धके ज्ञानप्रवाहः। अत एव हेतोः तमसः परम्। दीपः तु तमसः परं न भवितुमर्हति। किमर्थमिति चेत् ज्ञानं न प्रवहते, तदानीं तमो निरसनम् अभूत् चेदपि दीपेन विषयप्रकाशो न भवति। अतः तमसः अपेक्षयापि आत्मगतं ज्ञानम् अथवा आत्मस्वरूपम् इत्याकारकम् अत्यन्तमुत्कृष्टम्। अतः तमश्शब्दः यद्वर्तते तस्मात् उच्यमानः अन्धकारः तस्मात् परम्। तत्तमश्शब्देन किमुच्यते इति चेत् तमः किं प्रकृतिरेव।
अतः प्रकृत्यपेक्षयापि इदं परं श्रेष्ठं। तमः कथं परं प्रकृतिः इति चेत् तमः सूक्ष्मावस्था विशिष्टा प्रकृतिः। तमशब्दः सूक्ष्मावस्थप्रकृतिवचनः। भाष्यकाराः स्पष्टयन्ति तमः अन्यत् किमपि नास्ति, प्रकृतिरेव। प्रकृतेः अत्यन्तं सूक्ष्मावस्थाविशेषः एव। तस्मात् अयं प्रत्यगात्मा जीवः परः श्रेष्ठः उत्कृष्टः भिन्नः इति तु स्पष्टः। अतः प्रकृतिरेव आत्मा कदापि न भवति इत्यर्थः। प्रकृत्यपेक्षया सर्वथा भिन्नः। अतः प्राकृतिकम् इदं शरीरादिकं न कदापि जीवतत्वं क्षेत्रज्ञतत्वं। प्राकृतिकं प्रकृत्या एव संजातं यत् अहंकारादिकं वर्तते, बुद्ध्यादिकमस्ति, मनःप्रभृतिकमस्ति, इन्द्रियादिकमस्ति, पंचभूतानि वर्तन्ते, तानि कदापि जीवतत्वं भवितुं नार्हन्ति। अतः इदम् आत्मतत्वं सर्वथा प्रकृत्यपेक्षया भिन्नं, मुख्यप्राणात् भिन्नं, शरीरात् भिन्नं, बुद्धेः परम्। एवमेव सूक्ष्मावस्था या प्रकृतिः वर्तते तादृशप्रकृतेः अपेक्षयापि सर्वथा भिन्नं तत्त्वमिदम्, अतिरिक्तं तत्त्वमिदं क्षेत्रज्ञतत्त्वम्। परन्तु क्षेत्रं येषः विजानाति। अतः ज्ञेयात् ज्ञाता तु सर्वथा भिन्न एव भवेत्। अतः ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वत्र विष्ठितम् इति स्पष्टयति। इदं ज्ञानं जीवतत्त्वम् आत्मतत्त्वं। ज्ञानमिति चेत् ज्ञानैकाकारम्, अन्यः आकारः एतस्य क्षेत्रज्ञतत्त्वस्य कृते, जीवतत्त्वस्य कृते, आत्मतत्त्वस्य कृते, प्रत्यगात्मतत्त्वस्य कृते नास्ति। ज्ञानघनं ज्ञानस्वरूपं तद्विना अन्यः आकारः एव नास्ति तत्कृते। अतः तत् ज्ञानं न केवलं ज्ञानं, ज्ञेयमपि, ज्ञातुं योग्यमपि। स्वां स्वयं तु जानाति खलु। यद्यपि अहं भवन्तं न जानीयां, परात्मनः प्रत्यक्षः स्वस्मै न भवति। स्वमनसा स्वामेव अहम् अवगन्तुं शक्नोमि, न भवन्तं। परन्तु अहं मां विजानामि। अतः अहं मया ज्ञेयः। अतः ज्ञेयत्वमपि अस्ति तस्मिन्। अतः अयम् आत्मा प्रत्यगात्मा ज्ञेयः। ज्ञेयत्वादेव हेतोः स्वात्मज्ञानम् अपेक्षितम् इत्युच्यते। जब तक मैं मुझको ही नहीं जानता हूँ, तब तक हम कभी भी दूसरे को जानने का प्रयास करेंगे तो भी नहीं जान पाएंगे। अतः स्वमनसा स्वात्म प्रत्यक्षः भवेत्, स्वात्मानं विजानीयात्। अतः प्रत्यगात्मा ज्ञेयः, ज्ञातुं योग्यः, ज्ञानस्वरूपः ज्ञेयः, ज्ञानं ज्ञेयम्, एवं ज्ञानगम्यम् इत्यपि स्पष्टयति। ज्ञेयं केन ज्ञेयम् इति चेत् ज्ञानेन ज्ञेयम्। विषयभूतं यत् ज्ञानं वर्तते
तेनैव अयं ज्ञेयः ज्ञातुं योग्यः ज्ञानैकाकारम् इति ज्ञेयं किमिति ज्ञेयम् इति चेत् इदं ज्ञानैकाकारम् इति ज्ञेयं ज्ञानमेव अस्य आकारः तद्विना अन्यः आकारः एतस्य कृते नास्ति इति ज्ञेयम् अतः ज्ञानगम्यम् इत्युक्तं ज्ञेयम् इत्युक्तं तच्च ज्ञानगम्यं ज्ञानेन गम्यं केन ज्ञानेन चेत् अध्यात्मज्ञानौपैकत्वेन रूपेण ये ज्ञानविशेषाः पूर्वं प्रोक्ताः उपायरूपेण अमानित्वम् अदम्भित्वम् अहिंसा क्षान्तिः आर्जवम् अमानित्वादिगुणविशेषाः अस्मासु भवन्ति चेत् वयम् अस्मान् ज्ञातुं प्रभवामः अन्यथा तु न अमानी अदम्भी एवं हिंसारहितः एतादृशैः गुणैः विशिष्टः चेत् सः स्वाम् अवगन्तुं प्रभवति अतः अमानित्वादिभिः ज्ञानविशेषैः उक्तैः ज्ञानसाधनैः एतत् ज्ञेयं प्राप्यम् इत्यर्थः नाम आत्मतत्त्वस्य स्वरूपम् अवगन्तुं शक्यम् अन्यथा आत्मतत्त्वं प्राप्यमेव न भवति अस्तु ज्ञेयमिदम् अमानित्वादिभिः गम्यमपि कुत्र अस्ति तत् ज्ञातुं योग्यत्वेन रूपेण विद्यमानं तत्तत्त्वम् आत्मतत्त्वम् अध्यात्मतत्त्वं प्रत्यगात्मतत्त्वं जीवतत्त्वं कुत्र अस्ति यत् सर्वस्य हृदि विष्ठितं ज्ञान उक्तै हृदि सर्वस्य विष्ठितं सर्वस्य मनुष्यादेः हृदि विशेषेण अवस्थितं सन्निहितम् अत्यन्तं समीपे अस्ति कुत्रापि दूरे नास्ति अत्रैव वर्तते विशेषेण अत्रैव अवगन्तुं योग्यत्वेन रूपेण समीपे एव स्थितम् अतिदूरं कुत्रापि न गन्तव्यम् काशी काञ्ची अवन्तिका इत्यादि विशिष्टदेशादिषु गत्वा आत्मतत्त्वस्य अवगमनार्थं प्रयासस्य अपेक्षा नास्ति अत्रैव सन्निहितं वर्तते अत्रैव प्रकोष्ठे अवस्थाय यद् नेट्वर्क् द्वारा मोबैल् द्वारा एवञ्च इण्टर्नेट् द्वारा अधीत्य अवगन्तव्यम् इत्यर्थः ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितं ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ज्ञानं ज्ञेयं ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते इति क्षेत्रं तथा ज्ञानं ज्ञेयं च समासतः उक्तम् अत्र उपसंहारं करोति एतत्प्रकारेण एतावता इत्यर्थः अध्यायस्य आरम्भात् एतावदाभ्यन्तरेषु इत्यर्थः समासतः संग्रहेण इत्यर्थः उक्तं किमुक्तं किन्नाम क्षेत्रं किन्नाम ज्ञानं ज्ञानेन च ज्ञेयतत्त्वं यत् क्षेत्रज्ञतत्त्वं वर्तते तत् किम् इत्यादिकं समासतः संग्रहेण उक्तम् हे अर्जुन यः मद्भक्तः मदाश्रितः वर्तते
मामेव निरन्तरम् अनुध्यानेन ध्यायमानः सन् ध्यानं कुर्वाणः मां प्रवेष्टुमिच्छन् मच्छरणागतः यः वर्तते सः मया प्रोक्तम् एतत् विज्ञाय मद्भावाय मत्समानभावाय मम यः भावः वर्तते स्वभावः वर्तते गुणः वर्तते संसारे विद्यमानः अपि संसारेण सम्बद्धो न भवामि तादृशभावाय उपपद्यते यावत्पर्यन्तं क्षेत्रक्षेत्रज्ञविज्ञानं नावगतं भवति तावत्पर्यन्तं संसारे भूत्वा असंसारी भवितुं नार्हति यदा च एतद्विज्ञानम् अवगतं भवति तदानीं संसारेऽपि स्थित्वा प्रारब्धकर्मादिकं भुञ्जन् असंसारिरूपेण मद्भावेन मद्धर्मेण मत्समानरूपेण अत्रैव स्थातुं विद्यमानः भवितुमर्हति मद्भावाय उपपद्यते तदेव अत्र ब्रह्म समश्नुते इत्युच्यते जीवन्नेव मुक्त इव भवति इत्यर्थः अस्मिन्नेव लोके जगतीतले एव संसारमण्डले एव भवति परन्तु मुक्त इव कुत्रापि संस्पृष्टः न भवति गृहे एव भवति पत्नीपुत्रादिभिः सह भवति आश्रमे एव भवति गादीपतित्वं निर्वहति व्यवहारादिकं करोति तथापि संस्पृष्टः न भवति मुक्त इव भवति संसारे असंसारिस्वरूपतामवाप्नोति कः मुमुक्षुः इति क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः पूर्वं क्षेत्रं किमिति प्रोक्तमासीत् तदपि अत्र संस्मारयत् महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इत्याहत्य इत्यारभ्य संघातश्चेतनाधृतिः इत्येतावत्पर्यन्तेषु श्लोकेषु किं प्रोक्तं क्षेत्रतत्त्वं किमिति समासेन प्रोक्तं क्षेत्रं किं महाभूतानि अहङ्कारः बुद्धिः अव्यक्तम् एतदेव प्रकृतिः एतदेव क्षेत्रं प्रकृतिरेव क्षेत्रं खलु तदेव क्षेत्रं क्षेत्रं प्रकृतिं महाभूतादिकं यः जानाति सः क्षेत्रज्ञः सः कथं जानाति ज्ञातुं प्रभवति इति चेत् अमानित्वादिकं वर्तते चेदेव सः अवगन्तुं प्रभवति अतः अमानित्वम् इत्यादिना तत्त्वज्ञानार्थदर्शनं नाम 11 श्लोकपर्यन्तेषु अस्मिन्नेव अध्याये 7 श्लोकादारभ्य 11 श्लोको यो वर्तते तदाभ्यन्तरेषु तत्त्वज्ञानार्थदर्शनम् इत्यन्तेन आत्मतत्त्वस्य कृते यत् ज्ञानसाधनं वर्तते तदुक्तम् अध्यात्मतत्त्वं जीवतत्त्वं तत् अवगन्तव्यं तत् कथम् अवगन्तुं शक्यते इति चेत् अमानित्वादिकं वर्तते चेत् नाम अमानित्वादयः ज्ञानसाधनरूपेण विद्यमानाः गुणविशेषाः एतेषां गुणविशेषेण एव सः स्वयं स्वां प्रत्यगात्मानं जीवतत्त्वम् अवगन्तुं शक्नोति इत्यपि उपपादितं नाम उपायः अपि प्रोक्तः क्षेत्रज्ञानमपेक्षितं क्षेत्रं तु एतत् क्षेत्रज्ञज्ञानमपेक्षितं नाम स्वां स्वयं विजानीयात् तदर्थम् उपायः कः इति चेत् अमानित्वादयः
अमानित्वादि गुणसम्पादनं स्वयं यदा उपासकः साधकः करोति तदानीमेव सः स्वां स्वयं विज्ञातुमर्हति इति आत्मतत्त्वस्य ज्ञानसाधनमपि अत्रैव भणितम्। ततश्च तत् आत्मतत्त्वं किं, तस्य स्वरूपं किं तदपि 12 श्लोकादारभ्य 17 श्लोक आभ्यन्तरेषु अनादिमत्परं ब्रह्म इत्यारभ्य इदं क्षेत्रज्ञतत्वम् अनादि, इदं क्षेत्रज्ञतत्वं मत्परम्, इदं क्षेत्रज्ञतत्वं सर्वतः पाणिपादम्, इदं क्षेत्रज्ञतत्वं जीवतत्वं सर्वतः अक्षिशिरोमुखं, परिशुद्धात्मस्वरूपं किम् इति तदपि स्पष्टरूपेण अविभक्तं च भूतेषु विभक्तमिव च स्थितं, बहिरन्तश्च भूतानां सर्वत्रापि ज्योतिषामपि इदं ज्योतिः तत्कुत्र अस्ति सर्वस्य हृदि अत्रैव सन्निहितस्वरूपेण वर्तते इत्येतावत्पर्यन्तेषु इत्यन्तेन ज्ञेयस्य तस्य क्षेत्रज्ञस्य याथात्म्यं यथार्थस्वरूपं प्रोक्तं। यथा अर्थः वर्तते तथैव तदीयस्वरूपं, नाम परिशुद्धस्य तस्य आत्मनः स्वरूपं प्रोक्तम्। इदानीं तु वयमपि जीवाः, परन्तु अस्माकं स्वरूपं परिशुद्धं नास्ति। अस्माकं स्वरूपम् अस्माकीन प्रारब्धकर्मादिना आविष्टम्, अतः संकुचितम्। अत्र तु अनादिमत्परं ब्रह्म इत्यारभ्य हृदि सर्वत्र विष्टितम् इत्येतावत्पर्यन्तेषु तस्य जीवतत्त्वस्य याथात्म्यस्वरूपं यथार्थं ज्ञानं स्वरूपम् उपपादितं, परिशुद्धात्मस्वरूपं प्रोक्तम् इत्यर्थः। तदपि कथं संक्षेपेण प्रोक्तं, समासतः इत्युक्तं खलु। विस्तरशः तु वेदान्तादिषु नाम उपनिषत्सु अवगन्तव्यम्। अत्रापि अन्यान्य अध्यायेषु अन्यत्र यत् उपपादितं तदपि परामर्शं करोति चेत् अवगन्तुं प्रभवति। अतः अत्र तु समासतः प्रोक्तं, संग्रहेण प्रोक्तमेव अवगन्तुं शक्नोति। यतः संकुचितज्ञानः खलु जीवः, अतः समासेन प्रोक्तं तत् अवगच्छत्वम् इति अर्जुनं निमित्तं कृत्वा अस्मत्कृते उपदिशति। हे अर्जुन, मद्भक्तः भूत्वा एतत् विज्ञाय, यावत्पर्यन्तं मद्भक्तः मच्छरणागतः मदनुध्यानपरः न भवति तावत्पर्यन्तम् एतादृशं स्वरूपादिकमपि साक्षात्कृतम् अवगतं न भवति। अतः एतत् क्षेत्रयाथात्म्यं क्षेत्रात् भिन्नरूपेण इदं क्षेत्रज्ञतत्वम् अवगन्तुं यत् उपायं वर्तते, साधनं वर्तते, तद् उपायविषयकं याथात्म्यम्, अमानित्वादि उपायविषयकं याथात्म्यम् इत्यर्थः। विविक्तात्मस्वरूपप्राप्त्युपाय याथात्म्यं, विविक्तम् आत्मस्वरूपं विशेषेण स्थितं भिन्नम् इत्यर्थः। कस्मात् भिन्नं? क्षेत्रात् एतस्मात् भिन्नं। एतस्मात् क्षेत्रात् प्रकृतिमण्डलात् सर्वथा भिन्नत्वेन रूपेण अवगन्तुं तदीयं स्वरूपम् अवगन्तुम् उपायरूपेण साधनरूपेण विद्यमानं यत् अमानित्वादि गुणः तद्विषयकं यथार्थतज्ज्ञानमपि तद्याथात्म्यम् उपाययाथात्म्यम्। एवम् आत्मतत्त्वस्य अपि याथात्म्यम् अनादिमत्परं ब्रह्म इत्यादिना विविक्त तस्य परिशुद्धात्मनः स्वरूपमपि
विज्ञाय यदि एतत्त्रयमपि विजानाति क्षेत्रयाथात्म्यम् उपाययाथात्म्यं क्षेत्रज्ञयाथात्म्यं च यदि अवाप्नोति तदानीं त्वं मद्भावाय अर्हो भवति। मद्भावाय मद्गतगुणाय मत्समानः भवितुमर्हति। मयि योऽयं गुणः असंसारित्वगुणः वर्तते। अहमत्रैव अस्मि परन्तु संसारे न भवामि। असंसारित्वगुणः यो वर्तते तत्स्वभावः मत्स्वभावः असंसारित्वम्। असंसारित्वप्राप्तये त्वम् उपपन्नो भवति, युक्तो भवति, उपपद्यते। कियत् स्पष्टरूपेण भाष्यकाराः आचार्याः एतत् श्लोकस्य भगवता उपदिष्टस्य उपदेशस्य अर्थतत्त्वम् अस्मत्कृते स्पष्टयन्ति, उपपाद्य बोधयन्ति इत्यर्थः। इदं क्षेत्रं तथा ज्ञानं ज्ञेयं चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते। अग्रे प्रकृतिं पुरुषं चैव विध्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्। अथ अनन्तरं नाम 18 श्लोकादनन्तरम् ऊनविंशश्लोकादारभ्य इत्यर्थः। किं वक्ति? अत्यन्तविविक्तस्वभावयोः प्रकृत्यात्मनोः संसर्गस्य अनादित्वं संसृष्टयोः द्वयोः कार्यभेदः संसर्गहेतुश्च उच्यते। प्रकृतिः आत्मतत्वापेक्षया प्रत्यगात्मतत्वापेक्षया सर्वथा भिन्नः। तदेव इतः पूर्वं प्रोक्तम्। अयं क्षेत्रज्ञः क्षेत्रात् सर्वथा भिन्नः। कथं? द्वयोः अपि स्वभावः भिन्नः। अत्यन्तं विविक्तं स्वभावविशेषादिकं द्वयोः अपि। अतः प्रकृत्यात्मनोः भेदः। तादृशविविक्तस्वभावयोः अपि द्वयोः संसर्गः अस्ति, सम्बन्धः अस्ति। सः सम्बन्धः साधारणः इदानीम् आगत्य गच्छति इति न, अनादिः सम्बन्धः सः। अनादिः इति कथमिति चेत् अत्यन्तं सूक्ष्मे सर्वत्र व्याप्य विद्यमाने परमपुरुषे एव एकीभावं प्राप्य विद्यमानम्, एकवद्भावं प्राप्य विद्यमानं तत् उभयमपि। अतः अनयोः द्वयोः विविक्तस्वभावयोः अपि संसर्गः यो वर्तते सः अनादिः, आदिरहितः। तस्मिन् कारणे एव तस्मिन्नेव परमपुरुषे एव शरीरे शरीररूपेण शरीरिणी एव विद्यमानं, कारणावस्थायां कार्यावस्थायाम्। अतः संसर्गस्यापि अनादित्वम् अत्र उच्यते। प्रकृतिसंसर्गः जीवस्य अनादिः न परित्यक्तो भवति, इतः निर्गच्छति चेदेव भवति।
तदानीमपि भगवति यशः ऐक्यं प्राप्नोति तत्रापि तु तस्मिन्नपि तु कारणरूपेण तु तद्वर्तते एव परमपुरुषे। अतः अयं संसर्गः अनादिः। यदा च एषः स्वस्वरूपरूपेण भवति, प्रकृष्टप्रकाशः भवति, मुक्तः भवति, तदानीं सा प्रकृतिः एनं किमपि आकर्षणादिकं कर्तुं न शक्नोति, प्रभावयितुं न शक्नोति। अतः स्पष्टयति प्रकृत्यात्मनोः संसर्गः अनादिः। कुतः? इमौ द्वावपि अनादि। अतः अनादिभूतौ इमौ द्वावपि, प्रकृतिरपि आदिरहिता, जीवः अपि आदिरहितः। अतः उभयोः अपि नित्यत्वात् उभौ अपि सार्वकालिकौ, उभौ अपि पूर्वं यद् उपस्थितमासीत् इदानीमपि वर्तते, अग्रेपि उभयमपि भवति, भविष्यति। अतः विध्यनादि। अतः अनादित्वम् अनयोः, अनयोः संसर्गः अपि अनादिः। संसृष्टयोः अनयोः द्वयोः अपि कार्यभेदः अस्ति। प्रकृतेः विकारो भवति, आकारेण विकारो भवति, स्वरूपेण विकारो भवति, परन्तु जीवस्य विकारः स्वभावेन भवति, गुणेन भवति, कार्यावस्थायाम्। अतः कार्यभेदेन अनयोः द्वयोः अपि संसर्गहेतुः। कार्यः भिन्नभिन्नः, कार्यभेदेनैव अनयोः द्वयोः अपि संसर्गहेतुः। कार्यावस्थायां कथं? सः भोक्ता भवति, प्रकृतिः भोग्या भवति। प्रकृतिः भोग्य भोक्तृत्वे, पुरुषः भोक्तृत्वे हेतुः। एवञ्च एषः भोग्यरूपेण भवितुं हेतुः भवति, प्रकृतिविशेषः। अतः तयोः द्वयोः अपि कार्यभेदः यो वर्तते, तेन एव संसर्गः भवति अनयोः द्वयोः। कार्याधारेणैव संसर्गः, एकस्य भोक्तृरूपेण एकस्य भोग्यरूपेण इत्यर्थः। तत्कथम् उपपाद्यते अत्र? अतः उभयमपि विद्य अनादि इति विद्धि। विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्। सर्वेषां योऽयं विकारः वर्तते, तथा गुणाः वर्तन्ते, ते गुणाः अपि प्रकृतिसम्भवाः। सत्त्वरजस्तमोरूपेण गुणाः ये भवन्ति तेपि प्रकृतिसम्भवाः एव। विकारः अपि प्रकृतिसम्भवः एव। कथमिति उपपादयति भाष्यकारः। प्रकृतिपुरुषौ उभौ अन्योन्यसंसृष्टौ अनादि इति विद्धि। उभौ अपि अनादि इति विद्धि। उभौ अपि परस्परं संसृष्टौ युक्तौ, कार्यावस्थायां कारणावस्थायामपि इति विद्धि। बन्धहेतुभूतान् विकारान् इच्छाद्वेषादीन् गुणान् अमानित्वादिगुणान्
मोक्षहेतुभूतान् प्रकृतिसम्भवान् विद्धि। विकारानपि प्रकृतिसम्भवान् विद्धि, गुणानपि प्रकृतिसम्भवान् विद्धि इति स्पष्टयति। प्रकृतिसम्भवः प्रकृतिसम्बन्धः नास्ति चेत् अमानित्वादिगुणाः अपि न भवन्ति इत्यर्थः। समाजे लोके ओतप्रोतता यावत्पर्यन्तं न भवति तावत्पर्यन्तं साधकः मुमुक्षुः गुणैः भूषितः एव न भवति। गुणभूषणं नास्ति चेत् सः स्वात्मानमेव अवगन्तुं न प्रभवति। आरम्भादेव लोकपरिज्ञानमेव मत्कृते मास्तु, अहं तूष्णीं भवामि, अन्तर्निहितो भवामि, सर्वदा भगवत्परायणो भवामि, तदर्थमेव खलु मया संसारः त्यक्तः, गृह कनकादिकं वस्त्वादिकं धनादिकं सर्वं परित्यज्य खलु आगतम्, अतः किमपि मास्तु मत्कृते, अहं केवलं भगवता सह भवामि इत्येवं रूपेण विचिन्तयति चेत् तत्तादृशरूपेण सः भवितुं नार्हति यावत्पर्यन्तं स्वां स्वयं नावगच्छति। स्वां स्वयं तदानीमेव अवगच्छति यदा च एतस्मिन् अमानित्वादयः गुणाः विलसन्ति। ते गुणाः प्रकृतिसम्भवाः एव, अतः प्रकृत्या सह लोकेन सह अन्योन्यसंस्पर्शः संसृष्टता संगमः योजना अपेक्षिता, तद्विना न भवति। संसारे भूत्वा एव संसारात् जयः अवाप्तव्यः। संसारे भूत्वा एव लोके स्थित्वा एव लोके विद्यमान प्रकृतिः या वर्तते तत्सम्बन्धेनैव गुणाः अस्माभिः अवाप्तुं शक्यते। अतः अमानित्वादयः गुणाः प्रकृतिसम्भवान् विद्धि इत्येवं रूपेण वदति। यावत्पर्यन्तं प्रकृतिसम्बन्धः एव नास्ति, लोकसम्बन्धः एव नास्ति, जनसङ्गमः एव नास्ति, लोके एषः पूर्णरूपेण परिप्लुतः भवेत्। अत एव वैष्णवसम्प्रदायः, वैष्णवः एव परदुःखदुःखी भवितुमर्हति, करुणापरिपूर्णो भवितुमर्हति, लोके निमग्नो भवितुमर्हति, लोके विद्यमानानां कृते किं योग्यं किम् अयोग्यम् इत्येवं रूपेण विविच्य उपपादयितुमर्हति। तद्वारा एव एषः लोकं विज्ञाय तस्मात् भिन्नोऽपि भूत्वा तत्कृते मार्गदर्शनादिकं कर्तुमर्हति। यदि स्वयं तत्र परिप्लुतः एव न भवति, प्रविष्ट एव न भवति, तर्हि कथं वा विजानीयात्, नावगन्तुं प्रभवति। अतः एतत् स्पष्टयन्ति अत्र बन्धहेतुभूतान् विकारान् इच्छाद्वेषादीन् इत्यर्थः। बन्धस्य कृते हेतुभूताः गुणाः के? इच्छाद्वेषादयः। इच्छया बन्धितो भवति, द्वेषेणापि बन्धितो भवति। एवं यदा च अमानित्वादयः भवन्ति तदानीम् इच्छया बन्धितोपि न भवति, द्वेषेणापि बन्धितो न भवति। यतोहि द्वेषः एव न भवति, यतोहि इच्छा एव न भवति। नाम इच्छायाः नियन्त्रणं करोति, द्वेषस्य नियन्त्रणं करोति। यदा च नियन्त्रणं करोति तन्नियन्त्रणं कदा भवति इति चेत् अमानित्वादिगुणाः विलसन्ति चेत्। एते अमानित्वादयः गुणाः प्रकृतिसम्भवाः एव। अत एव अयं क्षेत्रज्ञः क्षेत्रं प्रकृतिं जानाति इति क्षेत्रज्ञः। अंडकोटिब्रह्माण्डरूपेण विद्यमानं प्रपञ्चमेव चेतनाचेतनात्मकं निखिलमपि एषः जानाति, विविक्तस्वरूपेण विजानाति। तदानीमेव एषः अमानित्वादिभिः गुणैः भूषितः सन् मोक्षस्य कृते कारणो भवितुमर्हति, मोक्षम् अवाप्तुं योग्यः भवितुमर्हति।
अतः अमानित्वादयः गुणाः मोक्षहेतुभूताः गुणाः। एते गुणाः प्रकृतिसम्भवाः एव। अतः तं वक्ति अर्जुनं, हे अर्जुन, अमानित्वादयः इमे गुणाः प्रकृतिसम्भवाः इत्येवं रूपेण विद्धि जानीहि। प्रकृतिसम्भवाः प्रकृत्या एव समुत्पद्यन्ते, प्रकृतिसम्बन्धेनैव जायते। प्रकृतिसम्बन्धः एव नास्ति चेत् अमानित्वं नायाति, अदम्भित्वं नायाति। अतः तदर्थम् एतत् सम्बन्धः अपेक्षितः एव। अत एव एषः तदीयप्रारब्धगुणाद्यप्रारब्धकर्माद्य आधारेण भगवता एतस्मिन् संसारमण्डले योजितः भवति। यस्य यावान् प्रकृतिसम्बन्धः अपेक्षितः तावता तं तत्र योजयति। तेनैव सः अमानित्वादिगुणैः भूषितो भवितुमर्हति स्वप्रयत्नेन परमपुरुषस्य अनुग्रहविशेषेण, नाम स्वीयेन साधनेन इत्यर्थः। अतः मोक्षहेतुभूतान् इमान् गुणान् उपादेयान् प्रकृतिसम्भवान् विद्धि जानीहि। पुरुषेण संसृष्टा इयम् अनादि है, विद्धि अनादि उभावपि अनादि इति विद्धि। इयम् अनादि अनादिकालप्रवृत्ता क्षेत्राकारपरिणता प्रकृतिः। एषा प्रकृतिः क्षेत्राकारेण परिणता, नाम सूक्ष्मा प्रकृतिः एव अंडकोटिब्रह्माण्डरूपेण अत्र परिणता वर्तते। कदा परिणामं प्राप्नोति? पुरुषेण संस्पर्शः भवति चेत्, संसृष्टा भवति चेत्, पुरुषेण सह प्राप्तसम्बन्धा इयं प्रकृतिः यद् क्षेत्राकारेण परिणता, अनादिकालप्रवृत्ता परिणता। कस्मात् इति चेत् अनादिकालात्, आदिरेव नास्ति। प्रकृतिः स्वविकारैः इच्छाद्वेषादिभिः पुरुषस्य बन्धहेतुः भवति। स्पष्टं स्वविकारैः नाम प्रकृतेः विकारैः इच्छाद्वेषादिभिः पुरुषस्य कृते बन्धहेतुः भवति। सा एव प्रकृतिः अमानित्वादिभिः, प्रकृतौ एव इच्छाद्वेषादयः वर्तन्ते, प्रकृतावेव अमानित्वादयः अपि भवन्ति, तत्सम्भवः एव इत्यर्थः। अतः पूर्वमेव उक्तं विकाराः इच्छाद्वेषादयः, गुणाः उपादेयरूपेण विद्यमानाः अमानित्वादयः, द्वयोः अपि प्रकृतिसम्भवत्वमेव। यदि इच्छाद्वेषादिविकारेषु भवति तर्हि बन्धितो भवति, अमानत्वादिगुणैः भूषितो भवति तर्हि मुक्तो भवति। सा एव अमानित्वादिभिः स्वविकारैः पुरुषस्य अपवर्गहेतुः भवति। विकारांश्च गुणांश्चैव प्रकृतिसम्भवान् विद्धि। इच्छाद्वेषादि विकारसम्बन्धो भवति चेत् बन्धः, एवम् उपायरूपेण विद्यमान अमानित्वादि गुणसम्बन्धो भवति चेत् मोक्षः, मुक्तः भवितुमर्हति, अपवर्गहेतुः भवति स एव इति। स्वविकारैः एव पुरुषस्य कृते बन्धहेतुः मोक्षहेतुश्च भवति इति विद्धि जानीहि इत्यर्थः। पुरुषहेतुः भवति इत्यर्थः। अतः प्रकृतिसम्भव विकारगुणः विकारगुणयोः सम्बन्धः कीदृशः अस्मत्कृते भवेत् इति अस्माभिः ज्ञेयः इत्येव भाष्यकाराः स्पष्टयन्ति। प्रकृतिं पुरुषं चैव
विध्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्। श्रीमते रामानुजाय नमः।